नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। महाराष्ट्रराज्यस्य मालेगांव विस्फोटनव्यवहारे 17 वर्षात् परं 7 आगस्खारान् मुम्बै NIA प्रत्येकन्यायालयः मोचितवन्तः। गूढालोचना संशयातीतरीत्या दृढीकर्तुं प्रोसिक्यूशन् पराजितः इति वादं कृत्वा एव 7 आगस्खारिणां मोचनं कुर्वन्ति। अष्टोत्तर-द्विसहस्रतमे वर्षे सेप्टेम्बर् मासस्य 29 दिने रात्रावेव महाराष्ट्र मलेगांव ग्रामे बिक्कू चौक् इति नगरे एव अत्यन्तं सम्भ्रमजनकं स्फोटनम् अजायत। स्फोटनस्य आघाते 6 जनाः मृताः, शताधिकाः मारिताश्च। मोटर् बैक् याने स्थापितं बॉम्ब् विस्फोटयित्वा एव स्फोटनम् अजायत। भाजपा संघस्य पूर्व लोकसभा MP युवसन्यासिनी च प्रज्ञा सिंह ठाकुर, लेफ्टिनेंट कर्नल प्रसाद पुरोहित प्रभृति 7 जनाः रक्षपुरुषैः निगृहीताः सन्ति। ते सर्वेपि हिन्दुतीव्रसङ्घटनायाः अभिनवभारतसङ्घटनायाः नेतारः प्रवर्तकाश्च आसन्। इरान् राष्ट्रात् तैलादि पेट्रोलियम उत्पन्नानां क्रयतारः 6 भारतसङ्घाः अमेरिका राष्ट्रस्य उपरोधे आगच्छन्ति। विदेशराष्ट्रेषु भीकरप्रवर्तनानि पश्चिमेष्या राष्ट्रेषु अस्थिरतां कर्तुमेव तैलाद् लभ्यधनम् इरान् राष्ट्रम् उपयुनक्ति इति अमेरिका विदेशमन्त्रकार्यालयः न्यवेदयत्। भारतराष्ट्र 6 सङ्घान् विना इन्दोनेष्या, UAE प्रभृतीनां राष्ट्राणां 20 सङ्घाः अपि उपरोधविषये आगच्छन्ति। धन्यवादः।